वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः अशोकस्तारणस्तारः शूरः शौरिजनेश्वरः विपुलशतावर्तः पद्मी पद्मनिभेषणः पद्मनाभोरविन्दाक्षः पद्मगर्भः शरीरमृतुः महर्तिर्वृद्धो वृद्धात्मा महाक्षो गरुडध्वजः अतुलशरभो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवासुदेवो मार्गो हेतुर्दामोदरः सहः महीधरो महाभागो वेगवानमिता उद्भवक्षो करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवस्थानः संस्थानस्थानदोत्सवः रतिः परमस्पष्टस्तुष्टः पुष्टः विरामो विरजो मार्गो नेयो नयोनयः रशक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरथोक्षजः परमेश्वरी परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः सावरस्थाणुः प्रमाणं बीजमव्ययम् अर्थो नर्थो महापुरुषो महाभोगो महाधनः महामखः नक्षत्रणेमिर्नक्षत्री क्षमः कामस्वमी विघ्नेभ्यो महेज्यश्च क्रतुः सदां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुब्रतस्सुखसुघोषसुखदस्मृतु मनोहरो जतर्को वीरबाहुर्विदारणः स्वापनस्य सौव्यापी नैकात्मा नैककर्मकृतु वत्सरो वत्सलो वत्सीरत्नगर्भोधनेश्वरः धर्मगुरुधर्मगुरुधर्मेक्षरमक्षरम् अविज्ञाता सहस्रासुरलक्षणः भवस्त्रीणि सर्वस्व सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवबुद्गुरो उत्तरो गोपतिर्गोप्ता ज्ञानगम्या प्रार्थना शरीरबुधबुद्भोक्ता कपीन्द्रो बुद्दक्षिणा सोमभो वृतः सोमा पुरुजित्पुरुषोत्तमा विनयो जय सत्यसन्धो दार्शारः सततापति जीवो विनयिता साक्षी मुकुन्दमितविक्रम अम्बो निधिरनन्तात्मा भवोदो दिशोऽन्तकः स्वाभाव्योदितमित्रा प्रमोदना आनन्दो नन्दनो नन्द सत्यधर्माद्रिविक्रम महर्षिं कपिलाचार्यं कृतज्ञमेदिनीपति त्रिपादं श्रीदशाध्यक्षो महाशण्डकृताकृत महावर गोविन्द शिशेनङ्करकाङ्कृति गुह्या कपिलो गणः गुप्तचक्रगदाधर वेदासाङ्गोचितं कृष्णोद्रसङ्घर्षः चिता अरुणो वार्णो वृक्ष पुष्कराक्षो मामन भगवानन्दीवनमाली अलायुधम् आदित्यो ज्योतिरादित्य सहिष्णुपतिसत्तम सुदन्नकङ्गपरिशुद्धारुणो दृढप्रदा दिक्सर्वदिव्यास वाचक्स्वतिर्नौनिता